व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटिगृचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविषदैरंशुभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति पटले सम्बद्धाः समेऽपि विद्वांसः सर्वे जिज्ञासवः छात्राः सर्वेपि सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति पटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। हैवर्ट् इति सूत्रस्य महाभाष्य व्याख्यानं प्रचलति साम्प्रतं। तत्र ह्यस्तने तत्र अयोगवाहानां कथं ज्ञानं करणीयम् यतोहि तेषाम् उपदेशः नास्ति। तदर्थम् अत्र भाष्यकारेण पूर्वं कथितम् अयोगवाहानां 8 पाठः करणीयः णत्वादिकार्यार्थम् एवं तत्र विचारितम्। अनन्तरं षर्षुजस्वभावषत्वे अनेन तत्र षर्ष्वपि अयोगवाहानां पाठः स्वीकृतः। अनेन सिद्धं भवति अयोगवाहानां 8 पाठः करणीयः षर्ष्वपि पाठः करणीयः। एतस्मिन् विषये विचारः सञ्जातः यत्र 8 कुत्र पाठः करणीयः षर्षु च कुत्र पाठः करणीयः एतस्मिन् विषये भूयान् विचारः सञ्जातः। तत्र 8 अयुणि घटकः यकारात् तस्मात् अनन्तरम् इकारात् पूर्वं तत्र अयोगवाहानां पाठः स्वीक्रियते। एवमेव तत्र षर्षु तत्र षकारस्य अनन्तरं पाठः स्वीक्रियते। तेन न काचित् हानिः भवति, अपितु ये तत्र यत् लक्ष्यसिद्धिप्रयोजनं वर्तते तस्य प्रयोजनस्य सिद्धिर्भवति चेत् 8 इत्यत्र अकारस्य अनन्तरं पाठः न क्रियते। इकारस्य अनन्तरम् उकारस्य अनन्तरं वा चेत् या ऋकारस्य अनन्तरं लिकारस्य अनन्तरं पाठः स्वीक्रियते तर्हि कः दोषः इत्यपि काचित् जिज्ञासा भवितुमर्हति। एतस्मिन् विषये विचारितमस्ति यत् चेत् अकारस्य अनन्तरम् अर्थात् अकारस्य किम् अकारस्य इकारस्य अनन्तरम् इकारस्य अनन्तरम् उकारस्य वा अनन्तरं वा पाठः स्यात् तर्हि इण् प्रत्याहारेऽपि अयोगवाहानां तत्र तेषां पाठः स्वीकरणीयः स्यात्। तेन किं स्यात् पयस्सु अत्रापि तत्र आदेशप्रत्यययोः इति सूत्रेण अत्र षत्वं स्यात्। अतः अकारस्य अनन्तरं चेत् पाठः स्वीक्रियते अयोगवाहानां इकारात् पूर्वं सः पाठः भवति। तत्र इण् प्रत्याहारे अयोगवाहानां प्रवेशः न भवति इति कृत्वा पयस् इत्यत्र कश्चन दोषः न भवति। एवमेव तत्र शरि इत्यत्रापि यदा षकारात् उत्तरं पाठः स्वीक्रियते तर्हि तत्र यर्त्वं झल्त्वं शर्त्वं च आगच्छति। तेन अन्ये ये विधयः सन्ति तेषां तत्र स्वरूपम् आगच्छति। चेत्
अन्यत्र पाठः स्वीक्रियते तर्हि तत्स्वरूपं नागच्छति। तस्माद् हेतोः शकारस्य अनन्तरं षट्सु पाठायोगवाहानां आठसु च आयुनित्यत्र आकारस्य अनन्तरं पाठः स्वीक्रियते। यद्यपि अयं विचारः तत्र नागेशेन अत्र उद्योते अथ च प्रदीपकारेण प्रदीपे तादृशः कश्चन उल्लेखः न कृतः, तथापि अन्यत्र टीकासु इत्थं प्रतिपादितं वर्तते। तो एवं रूपेण अयं विचारः सञ्जातः। अत्र भाष्यकारः योगवानाम् अशृणत्वम् इति नत्व कृते तथा विधानाय तत्र पाठः स्वीकृतः यस्य व्याख्यानं यस्तने जातं। षट्सु च पाठप्रसङ्गे जसभावस्य षत्वस्य च प्रयोजनमत्र दत्तं वर्तते। उभयस्य उदाहरणम् उपजिता उपजितुम् इति भवति। तत्र अत्र भाष्यकारः कथयति जसभावषत्वे अयम् उपजिः उपधमानीयोपधः पठ्यते तस्य जस्त्वे कृते उपजिता उपजितम् इति इत्येतत् रूपं यथा स्यात्। तो उपज आर्जवे इति धातुः तत्र उपज आर्जवे इति भवति। उपज आर्जवे अर्थात् तत्र पकारः भवति, पकारस्य पूर्वं तत्र यः विसर्गः तत्र उपधमानीयः भवति। अतः अत्र उपधमानीयोपधः, यतोहि पकारात् पूर्वः यः विसर्गः स एव उपधमानीयः भवति इति कृत्वा पकारयुक्तः अर्धविसर्गः एव उपधमानीयत्वेन गृह्यते। अतः उपज इति तत्र पाठः इति भाष्यकारस्य मतं वर्तते। तया रीत्या अत्र यः उपधमानीयः वर्तते तस्य जस्त्वं भविष्यति। कथं जस्त्वं भवति? झलां जस् झसि इति रूपेण अत्र झल इति पदेन तस्य ग्रहणं भवति, तेन तस्य स्थाने जस् भवति। कश्च जस् अत्र स्यात्? यतोहि अत्र यः उपधमानीयः सः पकारात् पूर्वः भवति, तस्य ओष्ठस्थानं भवति। ओष्ठस्थानिकः चष् भवति, बकारः इति पकारः भवति, तेन उपजो इति रूपं जायते। एवं रूपेण अत्र त्रिच् प्रत्यये कृते सति उपजिता, तुमन् प्रत्यये कृते सति उपजितुम् इति रूपं भवति। इति अत्र जस्त्वस्य विचारः अत्र वर्तते। एवमेव तत्र अत्रैव तादृशः विचारः भवति। यदि उपधमानीयोपधः पठ्यते उपजिजिषति इत्युपधादेरेव द्विर्वचनं प्राप्नोति। दकारोपधे पुनः नन्द्रा संयोगः इति प्रतिषेधः सिद्धो भवति। अत्र तत्र विकल्पद्वयं समागतम्। उपज इत्यस्य उपधमानीयोपधः पाठः स्वीकरणीयः, आहुषित दकारोपधः पाठः स्वीकरणीयः। दकारोपधे पाठे किं स्यात्, उपधमानीयोपधे पाठे किं स्यात् तावत् कश्चन विचारः अत्र भाष्यकृता विहितः। कश्च विचारः अत्र उच्यते। यदि उपधमानीयोपधः पठ्यते उपजिजिषति इति उपधमानीयादेरेव द्विवचनं प्राप्नोति। यतोहि अत्र यद्द्वितीयं भवति, अत्र उपज धातोः सन् प्रत्ययः उपजस इति भवति। अत्र एकाचोदे प्रथमस्य इत्यस्य अधिकारे एव अत्र द्वित्वादि विधायकानि यानि सूत्राणि सान्निध्यानि सन्ति, तर्हि उपज अयं धातुः तत्र अजादिः भवति। अर्थात् द्वितीयाचत्र जी इत्यस्य अर्थात् उपनिधि उपधमानीय विशिष्टस्य जी इत्यस्य अत्र द्वित्वं भवति। हलादिशेषे कृते तत्र उपधमानीयः एव तत्र शेषः स्यात्, तस्य स्थाने ब इति स्यात्।
तो ब इति तस्य सत्वात् अत्र स्वरूपं किं स्यात्? तो अत्र उब्विजिषति तो उबिब्जिषति इति रूपं स्यात्। उब्जिजिषति इति रूपं न स्यात्, अपितु उबिब्जिषति इति रूपं स्यात्। अतः अत्र दकारोपधा पाठः स्वीकरणीयः। दकारोपधा पाठः स्वीक्रियते चेत् नन्द्रा संयोगादः इति सूत्रेण तत्र प्रतिषेधः स्यात् द्वित्वस्य। द्वित्वस्य प्रतिषेधे अत्र उब्जिजिषति इत्येव रूपं भविष्यति, उबिब्जिषति इति रूपं न भविष्यति इति तत्र कश्चन विचारः। अत्र किञ्चित् विचारं कृतवान् प्रदीपकारः। अथापि पूर्वत्रा सिद्धम अदित्वे इति सिद्धम। यदि दुर्वचने पूर्वत्र जस्त्वम असिद्धम, अर्थात पूर्वत्रा सिद्धिम अदित्वे अत्र द्वित्वकार्यत्र पूर्वत्रा सिद्धम अत्र अदित्व विषये पूर्वत्रा सिद्धम इति लगति। यदि पूर्वत्रा सिद्धम इत्यस्य प्राप्तिर्भवति चेत् तदा पूर्वत्रा सिद्धिम अदित्वे अर्थात द्वित्व भिन्न विषये पूर्वत्रा सिद्धम भवति इति कृत्वा अत्र द्वित्वं भविष्यत्येव, तेन उबिब्जिषति इत्येव रूपं स्यात्। अत्र कश्चन विचारः उद्योतकारोऽपि कृतवान्। सः पूर्वं तत्र प्रश्नम् उपस्थाय वदति यत् पूर्वं द्वित्वे जस्त्वात् पूर्वमेव हलादिशेषे कथं उत्पद्मानीयस्य अभ्यासे जस्त्वं तत्र झष् परत्वाभावात् इति कश्चन प्रश्नः भवति। अर्थात तत्र पूर्वं द्वित्वं भवति जस्त्वात् पूर्वमेव, तो पूर्वं द्वित्वे जस्त्वात् पूर्वं हलादिशेषे उपद्मानीयस्य अभ्यासे जस्त्वं झष् परत्वाभावात् न भविष्यति। अभ्यासे चर्चितेन चर्त्वं यद् भवति तत्तु आंतरतम्यात् प्रकृतिचरां प्रकृतिचरः प्रकृतिसां प्रकृतिजसा इत्यनुसारेण अत्र तत्र प्रकृतिचरः एव स्यात्, अर्थात् उपध्मानीय एव स्यात्। अतः कथम् अयं विचारः कृतः वर्तते इति कश्चन प्रश्नः नागेशेन उत्थापितः। अनन्तरं कथयति यद् भाष्यक तत्र नागेशस्य यत् चिन्तनं प्रदीपकारस्य यत् चिन्तनं वर्तते तत् तर्कसङ्गतं न प्रतीयते। कथं न तर्कसङ्गतं प्रतीयते? उपध्मानीय श्रवणापादानेन अपि भाषसम्बन्धस्य, यतो उपध्मानीयस्य अत्र श्रवणं भवति। अन्ते तु द्वित्वे कृतेपि द्वित्वाश्रयस्य कार्ये कर्तव्यते असद्धत्वं न, अर्थात यदा तत्र एवं क्रियते यत उपध्मानीय उपधा यदा स्वीक्रियते तदा द्वित्वे कृतेपि द्वित्वाश्रयस्य कार्ये कर्तव्य सिद्धत्वं न भवति। कथं? पूर्वत्रा सिद्धियमदित्वे इत्यस्य अर्थः इत्यस्य अर्थः यत् परत्वात् जस्त्वे कृते हलादिशेषः, परत्वात् जस्त्वं भवति अनन्तरं हलादिशेषः भवति, अतः दोषः न भवति इति रूपेण तत्र साधितवान्। किन्तु सामान्य रूपेण यत् अस्माभिः विचार्यते, यथा भाष्यकारेण अत्र कथितं यदि उपध्मानीयोपधा पठ्यते उपजिजिषति इति उपध्मानीयादेरेव दुर्वचनं प्राप्नोति, तेन उबिब्जिषति एव रूपेण प्रयोगः स्यात्। अतः अयं पक्षः शोभनः नास्ति। अत्र दकारोपधः स्वीक्रियते चेत् तर्हि नन्द्रा संयोगादः इति प्रतिषेधः भविष्यति। दकारस्य बकारे कृते निपातनात् अत्र उपजिजिषति इति रूपं सिद्ध्यति रूपेण साधितम्। अतएव कश्चन अन्यः विचारः एतस्मिन् विषये नैव विहितः। उपध्मानीयोपधे तत्र दोषः, तत्र इष्टस्य रूपस्य सिद्धिर्न भवति, अनेन रूपेण साधितम्। अत्र दकारोपध विषयेपि कश्चन विचारः भवति। यदि दकारोपधः पठ्यते का रूपसिद्धिः स्यात्?
अथात्र तु उद्जिजिषति इति रूपं स्यात्। तत्र दकारः एव श्रूयेत, बकारः न श्रूयेत। तदा उच्यते दकारोपधा पठ्यते कारूपसिद्धिः उपजिता उपजितुम् इत्येव। अर्थात् त्रकारस्य तत्र बकारः भविष्यति। कथं भविष्यति? तत्र उच्यते असिद्धे भ उपजेः इति वार्तिकं वर्तते। इदमस्ति स्तोः श्चुनाश्चुः इति ततो वक्ष्यामि भ उपजेः। उपजेः श्चुनः सन्निपाते भो भवति। अर्थात शकार चवर्ग योगे विद्यमानम तत्र शकार चवर्ग योगे तत्र तवर्गस्य भकारः भवति एवं रूपेण। अत्र चवर्गस्य उपजय इत्यत्र चवर्गस्य योगः वर्तते जकारस्य। तो तस्य योगे विद्यमानः यः दकारः तत्र भकारः भविष्यति। भ उजे यानी उपजे इत्यत्र तवर्गस्य स्थाने भकारः भविष्यति सकार चवर्गस्य योगे। एवं रूपेण तत्र कश्चन विचारः सञ्जातः। तेन अत्र जब चवर्गस्य योगः जकारस्य योगः वर्तते अतः दकारस्य स्थाने भकारः भविष्यति जस्त्वा तत्र बकारः भविष्यति। तेन उपजिता उपजितं रूपं स्यात्। अत्र प्रश्नः भवति स्तोश्चुनाश्चुः इति सूत्रस्य अनन्तरं भ उपजेः इति सूत्रस्य या उपजेरभः इति सूत्रस्य यः विचारः भवद्भिः क्रियते तो सन्यासः एवं रूपः भवदुक्तः अत्र स्वीकरणीयः। तस्य पाठः तथा मंतव्यः वा इति कश्चन तत्र प्रश्नः उत्थापितः भाष्यकारेण। अतएव भाष्यकारः कथयति तत्तर्हि वक्तव्यं तथा उपजेरभः इति सूत्रं करणीयं वा तथा न वक्तव्यं। निपातनादेव सिद्धम्। एतस्य किं तात्पर्यम्? भाष्यकारः विचार समये अनेकान् विकल्पान् तत्र प्रदर्शयति। अयमपि विचारः भवितुमर्हति, अयमपि विचारः भवितुमर्हति। किन्तु यदा सिद्धान्ततया विचार्यते तदा यस्मिन् तर्के विचारे लक्ष्य सिद्धिरपि स्यात् अथ च गौरवमपि न भवेत् एवं भूतः विचारः एव स्वीकरणीयः भवति। चेत् उपजेरभा या भ उपजेः एवं रूपेण किमपि नवीनं सूत्रम् अत्र स्वीक्रियेत केवलम् एकस्यैव प्रयोगस्य सिद्धये अन्ये उपायाः तत्र न भवेयुश्चेत् तदा तु वक्तुं शक्यते। किन्तु उपायाश्चेत् अन्ये वर्तन्ते तर्हि तस्य अधिकस्य सूत्रस्य पाठः नैव स्वीकरणीयः। अतः भगवान् भाष्यकारः एवं तत्र प्रायः सर्वत्र वक्ति न वक्तव्यं। तर्हि तस्य लक्ष्य सिद्धि कथं स्यात्? निपातनादेव सिद्धम्। अर्थात् निपातनात् सिद्धं भवति। निपातनं नाम किम्? सूत्रकारस्य तथा भूतस्य लक्ष्यस्य प्रयोगः। तो प्रयोग सामर्थ्यादपि लक्ष्य सिद्धिरनुमीयते। एतस्य तात्पर्यमिदं भवति। अतएव कथयति किं निपातनं? भोजन्युब्जौ पाण्युपतापयोः। अत्र न्युब्ज इति निपूर्वको भुज इति न्युब्ज इति निपातनं भवति। पाण्यर्थे उपताप अर्थे। तो न्युब्ज इत्यत्र यः दकारः सः तत्र बकारः कथितः वर्तते। अनेन निपातनेन ज्ञायते उपज इति उपध्वनि उपधा नास्ति अपि दकारोपधा वर्तते।
तस्य दकारस्य स्थाने अत्र निपातनात् बकारः भवति, तेन उब्ज इति रूपं जायते, तेन उब्जिता उब्जितु इति भवितुमर्हति। अत्र पुनः अपि कश्चन तर्कः उत्थापितः। इहापि तर्हि प्राप्नोति अभ्युद्गः समुद्गः इत्यत्र। अत्र उच्यते यत् अत्र उब्ज इति वर्तते धातु, अभिपूर्वक उब्ज धातु, संपूर्वक उब्ज धातु। तत्र अभ्युब्ज समुद्ब्ज इत्यत्र घ प्रत्ययः भवति। अनन्तरम् अत्र जकारस्य कुत्वे सति गकारे कृते अभ्युद्गः समुद्गः इति रूपं सिद्ध्यति इति तत्र पूर्वपक्षीयः विचारः। अनन्तरं तत्र भाष्यकारः सिद्धान्तसम्मतं विचारं कथयिष्यति। तो अत्रापि अकुत्वविषये तन्निपातनं स्यात् तर्हि अभ्युद्गः इति रूपं समुद्गः इति रूपं न स्यात्, अपितु अभ्युब्जः अभ्युब्गः समुद्गः इति रूपं स्यात्। अत्र अभ्युद्गः समुद्गः इति रूपं कथं संजातम्? यतोहि उद्ज इति यदा दकारोपधा पाठः तर्हि उब्ज इत्यस्य उद्ज इति पाठः। तो उद्ज इति पाठे घ प्रत्यय कृते सते तत्र दकारस्तु दकारः एव स्यात्, जकारस्य कुत्वात् गकारे कृते उद्गः अभिपूर्वकत्वात् अभ्युद्गः संपूर्वकत्वात् समुद्गः इति रूपम्। तेन अत्रापि उब्जेरभः इत्यस्य पृथक् रूपस्य सत्वात् अत्र भकारः स्यात् अथवा निपातनादपि तत्र बकारः स्यात्। तो अभ्युद्गः इत्यस्य स्थाने अभ्युब्गः समुद्गः इति रूपं स्यात्, अभ्युद्गः समुद्गः इति रूपं न स्यात् इति कश्चन विचारः अत्र उत्थापितः। तदा उच्यते अकुत्व विषये तन्निपातनम्, अर्थात् तत्र तन्निपातनं यद् भवति यत्र कुत्वं न भवति तत्र तन्निपातनं भवति, यत्र च कुत्वं भवति तन्निपातनं तत्र न भवति इति तथा कल्प्यते। तेन उब्जिता उब्जितुम् इत्यत्र कुत्वं नास्ति इति कृत्वा तत्र तादृशः तत्र निपातनं भवति, तादृशं निपातनं समुद्गः अभ्युद्गः इत्यत्र यतोहि कुत्वं भवति चजोः को गृह्ण्यतो इति सूत्रेण अस्माद्धेतोः अत्र निपातनं तादृशं न भवति इति कश्चन विचारः वक्तुं शक्यते इति भाष्यकारः समाहितवान्। पुनरपि कथयति यतोहि निपातनं यदा क्रियते तन्निपातनं सर्वत्र भवति, तर्हि अकुत्व विषये भवति अन्यत्र न भवति इति पृथक्तया यत् कल्पनं तत् तर्कसङ्गतं नैव प्रतीयते इति कृत्वा अथवा इत्युक्तिः वर्तते भाष्यकारस्य। अथवा नैतत् उब्जेः रूपं गमे रेतत् तत्र अभि द्युपसर्गाड्डो विधीयते, अभ्युद्गतः अभ्युद्गः समुद्गतः समुद्गः। अर्थात् अत्र अभ्युद्गः इति यद् रूपं वर्तते समुद्गः इति रूपं वर्तते तत्र अभिपूर्वक उब्जधातोः संपूर्वधातोः एतत् रूपद्वयम् एतन्नास्ति, अपितु गमधातोः एतत् रूपम्। तो अभिपूर्वक उत्पूर्वक गमधातोः अद्गमेर् डः इति सूत्रेण तत्र ड प्रत्ययः वर्तते। तेन अभ्युद्गः संपूर्वक उत्पूर्वक गमधातोः अपि ड प्रत्यय कृते सति समुद्गः इति रूपं भवति। तो नैतत् उब्जेः रूपं गमेरेतत् द्युपसर्गात् डो विधीयते। अत्र डो प्रत्ययः गमधातोः वर्तते उसर्गद्वय विशिष्टात् गमधातोः, तेन अभ्युद्गतः इति अभ्युद्गः
अतः अभ्युद्गतः अत्र गतः इत्यतः तत् प्रत्ययः तत्र कर्तरि वर्तते। यथा रामः गतः रामः ग्रामं गतः एवं रूपेण तत्र कर्तरि अपि तः प्रत्ययः भवति। अतः अभ्युद्गतः अभ्युद्गः समुद्गतः इति समुद्गः इति रूपेण भवति। एवं रूपेण समाहितम्। अनेन किं सिद्धं भवति? अनेन इत्थं सिद्धं भवति यत्र जस्भावस्य यत् प्रयोजनम् अत्र षर्षु विषये दत्तम् उपजिता उभितम् इति विषये तत्र तत्प्रयोजनं नास्ति, यतोहि तत्र भिन्नं रूपं सिद्धेत इति कृत्वा अत्र दकारोपधः एतस्य स्वरूपं ग्राह्यं। तत्रापि उच्यते अत्र दकारोपधः स्वरूपोऽपि स्वरूपमपि नास्ति, अपितु तत्र उपज इति निपातनमेव वर्तते। तो निपातनादेव तत् सिद्धं भविष्यत्, तस्य कृते तदर्थः नास्ति। तत्र प्रयोजनद्वयं तत्र प्रयोजनान्तरं तत्र प्रदर्शयति षत्वं च प्रयोजनं। सर्पिषु धनुषु अत्र सर्पिष् शब्दः सकारान्तः, तस्य विसर्गे कृते सति सर्पिः सु इति भवति। अत्र प्रयोजनं वर्तते। किं प्रयोजनमस्ति सर्पिषु धनुषु इत्यत्र चेत् शर् प्रत्याहारे अयोगवाहानां पाठः स्वीक्रियते तर्हि शर् प्रत्याहारे तेषां ग्रहणं स्यात्। तेन शर् व्यवायेपि इति सूत्रेण सर्पिषु धनुषु इत्यत्र षत्वं स्यात्, अन्यथा षत्वं न भविष्यति। एवमेव नुम् विसर्जनीय शर् व्यवायेपि इति विसर्जनीय ग्रहणं न कर्तव्यम्। अत्र विसर्जनीय ग्रहणस्यापि आवश्यकता न भविष्यति। अयम् अपरः तत्र लाघवः भवति। एवं षत्वम् अस्य प्रयोजनं वर्तते। भाष्यकारः कथयति अत्र विसर्जनीय ग्रहणस्य नुम् विसर्जनीय शर् व्यवायेपि इति सूत्रे यथा विसर्जनीय ग्रहणस्य आवश्यकता नास्ति तथैव नुम् ग्रहणस्यापि आवश्यकता नास्ति। नुमश्चापि तर्हि ग्रहणं शक्यम् अकर्तुम्। नुमः इत्यस्यापि ग्रहणं न करणीयं भवति। कथं? सर्पिंषि धनुंषि अनुस्वारे कृते शर् व्यवाये इत्येव सिद्धम्। तो सर्पिंषि धनुंषि इत्यत्र यत् षत्वं भवति तत् षत्वं यतोहि यः अनुस्वारः अयोगवाहे तस्य ग्रहणात् तर्हि शर् ग्रहणेनैव तत्र अनुस्वारस्यापि ग्रहणं स्यात्। अनुस्वार्थं तत्र नुम् ग्रहणं व्यर्थ आवश्यकं नास्ति इति कृत्वा नुमश्चापि ग्रहणं शक्यं कर्तुम् इति वदति। कथं सर्पिंषि धनुषि इत्यत्र स्यात्? यतोहि तत्र नुम् वर्तते, अनुस्वारे कृते शर् व्यवाये इत्येव सिद्धम्। यदा अनुस्वारः भवति अनुस्वारत्वेनैव तस्य ग्रहणं स्यात् नुमः, अतः नुमः पृथक् ग्रहणं नास्ति, न करणीयम् इत्यर्थः। भगवान् भाष्यकारः तस्मिन् विषये समाधानं वदति, नहि नुमः ग्रहणम् आवश्यकं वर्तते। अवश्यं नुमः ग्रहणं कर्तव्यम्। कथं नुमः ग्रहणं कर्तव्यम्? अनुस्वार विशेषणं नुम् ग्रहणम्, अर्थात् नुम् स्थानिकः यः अनुस्वारः तस्यैव ग्रहणं भवेत्, अन्यस्य अनुस्वारस्य ग्रहणं न भवेत् इति कृत्वा तत्र नुम् ग्रहणम् आवश्यकं वर्तते। एतदर्थमेव तत्र नुम् ग्रहणं कृतं वर्तते। अनुस्वार विशेषणं नुम् ग्रहणं वर्तते। नुमः यः अनुस्वारः तत्र यथा स्यात् इयमाभूत् पुंस्। पुंस् इत्यत्रापि यद्यपि अनुस्वारः वर्तते किन्तु सः अनुस्वारः म स्थानिकः वर्तते, नुम् स्थानिकः नास्ति। अस्मात् हेतुः पुंस् इत्यत्र शर् व्यवायेपि इत्यनेन षत्वं न भवति। तेन पुंस् इत्यत्र दन्तसकारः एव भवति, मूर्धन्यषकारः न भवति।
किन्तु सर्पेषु धनुषु इत्यत्र नहीं, तत्र सर्पींषि धनुंषि इत्यत्र किं भवति? मूर्धन्यषकारः भवति। यतोहि सः अनुस्वारः नुमस्थानिकः। तो नुमस्थानिकस्य अनुस्वारस्य ग्रहणाय एव अत्र नुम विसर्जनीय शर्वेवाय इति सूत्रे नुम ग्रहणम् आवश्यकं, विसर्जनीय ग्रहणम् आवश्यकं नास्ति इति तत्र वदति। अग्रे तथा कथयति अथवा अविशेषेण उपदेशः कर्तव्यः। अर्थात् तत्र अविशेषेण, अविशेषण नाम तत्र प्रयोजन विशेषम अनपेक्ष सकल प्रयोजनोद्देशेन यत् तत्र उपदेशः करणीयः। न केवलं षत्व प्रयोजनमादाय णत्व प्रयोजनमादाय तत्र षर्षु अयोगवाहनां पाठः स्वीकरणीयः, अपितु यानि यानि प्रयोजनानि लक्ष्य सिद्धये वर्तन्ते सर्वेषां प्रयोजनानां सिद्धये सामान्येन षर्षु अयोगवाहनां पाठः स्वीकरणीयः इत्येव पक्षः ज्यायान् इति भाष्यकारस्य कथनं वर्तते। तो अथवा अविशेषेण उपदेशः कर्तव्यः। तत्र यद् यत् प्रयोजनं भवति तस्य तस्य सिद्धिर्भवतु। एतत् प्रयोजन साधना एव उपदेशः, एतत् प्रयोजन साधना उपदेशः एवं रूपेण कश्चन भिन्नः तत्र विशेषः विचारणः करणीयः इत्यर्थः इति तात्पर्यम्। अथवा अविशेषेण उपदेशः कर्तव्यः। अत्र यतोहि यावत् चिन्तनं भवितुमर्हति तावत् तच्चिन्तनं करणीयमेव। एवं नास्ति यत् केवलम् एकेनैव वाक्येन किमपि सिद्धान्तभूतं समाधानम् आश्रयणीयम् इति भाष्यकारस्य काचन तत्र कला भवति। तादृशी ही तत्र स्थितिर्भवति भाष्यकारस्य। अतएव अत्र विचार्यते किं प्रयोजनम्। अर्थात् अविशेषेण चेत् षर्षु पाठः स्वीक्रियते योगवाहनं, तर्हि किं प्रयोजनं स्यात्? तदा उच्यते तत्र प्रयोजनम् अनेकानि प्रयोजनानि सन्ति। अविशेषे संयोगोपधा संज्ञालोन्त्य द्विर्वचनस्थनिर्भाव प्रतिषेधाः चेत् अविशेषेण पाठः स्वीक्रियते तर्हि संयोग संज्ञा उपधा संज्ञा अलोन्त्य विधि द्विर्वचनस्य विधि स्थान विद्भावस्य विधि एवं भूता ये विधयः तेषां प्रतिषेधाय कश्चन भिन्नः यत्नः करणीयः भवेत्। अविशेषेण संयोग संज्ञाः प्रयोजनम्। यथा उपजकः इत्यत्र यदा उपध्मनीयः स्वीक्रियते, उपध्मनी उपधा उपज इति स्वीक्रियते, तर्हि अत्र उपध्मानीयः अपि हलसंज्ञकः भवति। जकारस्तु हलसंज्ञकः अस्त्येव इति कृत्वा अत्र हलद्वयमादाय हलोनन्तरः संयोगः इति सूत्रेण उपध्मानीय जकारयोः संयोग संज्ञा भविष्यति। तेन संयोगे गुरु इति सूत्रेण उपजकः इत्यत्र उकारः यः वर्तते सः गुरुसंज्ञकः स्यात्। उपजकः कस्यचित् नाम, तो उपजको इति संबोधने उच्चारणे तत्र गुरोर्नितोऽनन्तापेककस्य प्राचाम् इति सूत्रेण अत्र गुरुभूतस्य उकारस्य उपजक इत्यत्र प्लुतः स्यात्। अतः अविशेषेण एतस्य पाठः स्वीकरणीयः। उपजक इत्यत्र गुरु संज्ञा विधानाय, अतएव हलोन्तरा संयुति संयोग संज्ञा भवति, संयोग इति गुरु संज्ञा भवति, गुरोः इति प्लुतो भवति इति एकं प्रयोजनं वर्तते। द्वितीयं प्रयोजनम् उपधा संज्ञा च प्रयोजनं भवति। दुष्कृतं निष्कृतं दुष्पीतं निष्पीतम्। अत्र कारण
दुस् दुर् निस् निर् एवं भूतं तत्र उपसर्गाणां स्वरूपं वर्तते। यदा दुस् इति उपसर्गः निस् इति उपसर्गः भवति उपसर्गे तत्र सकारस्य रुत्ते रेफस्य विसर्गे कृते दुः कृतं निः कृतम् इति भवति। अत्र यः विसर्गः तस्य तत्र अयोगवाहे पाठात् तत्र तम अल्त्वेन गृहीत्वा अलुन्त्यात् पूर्व उपधा इति सूत्रेण अत्र उपधा संज्ञा भविष्यति उकारस्य। तेन इदुपधः दुः इति स्यात् उदुपधः दुः इति स्यात् इदुपधः निः इति स्यात्। तेन इदुपधश्च प्रत्ययस्य इस सूत्रेण यः विसर्गः वर्तते दुः इति निः इति तस्य स्थाने मूर्धन्य सकारस्य विधाने सति दुष्कृतं निष्कृतम् इति रूपं सिद्ध्यति। एवमेव दुष्पीतं निष्पीतम् इत्यत्र इति रूपं सिद्ध्यति। अत्र उपध्मानीयम् आदाय यतोहि तत्र यः विसर्गः तस्य कुपोः अकापो इति सूत्रेण जिह्वामूलीयः भवति। दुष्पीतं निष्पीतम् इत्यत्र उपध्मानीयः भवति। तो एकदा तत्र जिह्वामूलीयः एकदा तत्र विसर्गः एकदा तत्र दुष्पीतम् इत्यत्र उपध्मानीयः एकदा विसर्गः। तो विसर्गपक्षेऽपि विसर्गस्य ग्रहणं भवति उपध्मानीय जिह्वामूलीय पक्षेऽपि तत्र ग्रहणं भवति। अनया रीत्या तत्र पक्षद्वयेऽपि अर्थात् विसर्गपक्षेऽपि जिह्वामूलीय पक्षेऽपि विसर्गपक्षेऽपि उपध्मानीय पक्षेऽपि दु इत्यस्य निघटकस्य इ इत्यस्य तत्र उपधा संज्ञायाः सत्वात् अत्र कार्यं सम्पद्यते। एवं रीत्या अत्र तत्र प्रयोजनं भवितुमर्हति अयोगवाहानां षट्सु पाठस्य सत्वात्। तदा उच्यते तत्र उपधा संज्ञा रूपं यत् प्रयोजनं भवद्भिः प्रदत्तं तत् प्रयोजनं साधु नास्ति। तस्य उपायान्तरेणापि तत्र समाधानं भवितुमर्हति। प्रयोजनं तदेव भवति तद्विना यस्य उपपत्तिः न भवितुमर्हेत्। अत्र तु तद्विनापि तस्य उपपत्तिः भवति इति कृत्वा तादृशं प्रयोजनं तत्र न स्वीकरणीयम्। तर्हि कथं तस्य प्रयोजनसिद्धिः स्यात्? तो नैतदस्ति प्रयोजनं न इदुपधग्रहणेन विसर्जनीयो विशेष्यते। अर्थात् इदुपधस्य विसर्जनीयस्य मूर्धन्यः शकारः भवति एवं रूपः अर्थः इदुपधश्चाप्रत्ययस्य इति सूत्रस्य नास्ति। तर्हि कः अर्थः वर्तते एतस्य सूत्रस्य? किं तर्हि सकारः विशेष्यते अर्थात् इदुपधस्य सकारस्य यो विसर्जनीयः इदुपधस्य सकारस्य यः विसर्जनीयः तस्य स्थाने मूर्धन्यः शकारः भवति इति तस्य स्वरूपं वर्तते सूत्रस्य। इदुपधस्य विसर्गस्य उदुपधस्य विसर्गस्य स्थाने मूर्धन्यः शकारः भवति इति अर्थः नास्ति। अर्थात् यः विसर्जनीयः तस्य विशेषणम् इदुपधस्य इति उदुपधस्य इति नास्ति। अपि तु एते विशेषणे सकारस्य भवतः इदुपधस्य सकारस्य उदुपधस्य सकारस्य यः विसर्जनीयः तस्य स्थाने मूर्धन्यः शकारः भवति इति सूत्रार्थः करणीयः। अनेन अत्र कश्चन दोषः न भवति। अतः एतत् प्रयोजनं न भवितुमर्हति अत्र अयोगवाहानाम्। अथवा अत्र उपधा ग्रहणं न करिष्यते। अत्र इदुदोः चाप्रत्ययस्य इति रूपं स्यात्।
अथवा उदाग्रहणं ईदुद्भ्यां तु परम विसर्जनीयं विशेषयिष्यामः। ईदुद्भ्यां इत्यस्य विसर्जनीयं विशेषः ईदुद्भ्याम् उत्तरस्य विसर्जनीयस्य इत्यर्थं स्वीकुर्मः एतस्य सूत्रस्य। तेन ईदुद्भ्याम् उत्तरं यद् विसर्जनीयं तस्य स्थाने मूर्धन्यः षकारः भवति। तर्हि न कश्चन दोषः स्यात्। तो एवं रूपेण अत्र प्रयोजनं तस्य वारितम्। अतः ईदुद्भ्याम् उत्तरं यत्किमपि यः कश्चन विसर्जनीयः भवति तस्य स्थाने भवति। तो अनेन लाभः कः स्यात्? कः लाभः स्यात्? तो अत्र लाभः अयमेव भविष्यति। केवलम् ईदुपधस्य सकारस्य विसर्जनीयस्य मूर्धन्यः षकारः, ऊदुपधस्य सकारस्य विसर्जनीयस्य मूर्धन्यः षकारः इत्यर्थः भवति। तर्हि दुस् इति उपसर्गमादाय निस् इति उपसर्गमादाय यदा दुष्कृतं निष्कृतम् इति रूपं भवति तदा तथा भवितुमर्हति। किन्तु निर उपसर्गमादाय दुरु इति उपसर्गमादाय यत्र कृतम् इति पदे परे तत्र षत्वं न स्यात्। तत्र रेफस्य विसर्गस्य तत्र सत्त्वात्। यदा इत्थं क्रियते तर्हि ईदुद्भ्याम् उत्तरम् उत्तरस्य विसर्गस्य स्थाने सकारः भवति इत्युच्यमाने अत्र निर इति विसर्गस्यापि ग्रहणं भवति, दुर् इति विसर्गस्यापि ग्रहणं भवति। तो निर इति उपसर्गमादाय अपि निष्कृतं, दुर् इति उपसर्गमादाय अपि दुष्कृतं इति रूपं सिद्ध्यति। अयं कश्चन विशेषलाभः जायते अनया रीत्या। अतः एवं रूपेण तत्र पाठः स्वीकरणीयः। ईदुद्भ्याम् उत्तरस्य शः इति तत्र रूपं स्यात्। अतः अत्र प्रयोजन विसर्जनीयस्य नास्ति। उबधा संज्ञा प्रयोजनं तद्वारितं भगवता भाष्यकारेण। अलोन्त्य विधिश्च प्रयोजनम्। अलोन्त्य विधि अर्थात अलोन्त्यस्य इति प्रवृत्तये तत्र विधि भवति। प्रयोगः अत्र वर्तते वृक्षस्तरति प्लक्षस्तरति। अलोन्त्यस्य विधयो भवन्ति इति अलोन्त्यस्य षत्वं सिद्धं भवति। अत्र वृक्ष सु तत्र पक्षद्वयं भवति। पदसाधुत्व पक्ष वाक्य संस्कार, पद संस्कार पक्ष वाक्य संस्कार पक्ष। तो वाक्य संस्कार पक्षे वृक्षसु वृक्षधा शब्दः वर्तते। त्रिप्लवनतरणयोः इति धातुः वर्तते। तदा तत्र वाक्य संस्कार पक्षे वृक्षसु त्रिति इति अवस्था भवति। त्रिति इत्यत्र शपि गुणे रपरे वर्णसम्मेलने तरति इति वृक्षसा इत्यत्र सकारस्य रुत्वे विसर्गे विसर्जनीयसा इति सूत्रेण षत्वे सत्वे कृते सति वृक्षस्तरति प्लक्षस्तरति रूपं जायते। अत्र वृक्षः तरति प्लक्षः तरति इत्यवस्थायां विसर्जनीयस्य सः यः स भवति सः स विसर्जनीयस्य स्थाने सूत्रस्य अत्र विसर्जस्य इति सूत्रस्य अयम् अर्थः नास्ति यत्र विसर्गस्य स्थाने सकारः भवति। यतोहि यत्र षष्ठी सूर्यते तेन अत्र अलोन्त्यस्य इति सूत्रस्य प्रवृत्तिः भवति। कथम् अलोन्त्यस्य सूत्रस्य प्रवृत्तिः? यतोहि अत्र पदस्य अधिकारः। यतोहि पदस्य इति यत् सूत्रं वर्तते तत् सूत्रम् अष्टमाध्यायस्य प्रथम पादस्य एतत् सूत्रं तत्र षोडशतमं सूत्रं वर्तते। एतस्य अधिकारः तत्र अष्टमाध्यायस्य तृतीये पादे अपादान्तस्य मूर्धन्यः इति यावत् एतस्य अधिकारः। तेन पदस्य विसर्जनीयस्य इति स्यात्। अत्र येन विधिस्तदन्तस्य इति परिभाषया अत्र तदन्त विधि स्यात्।
तेन पदान्तस्य विसर्जनीयस्य सकारः भवति इत्यर्थः स्यात्। तो पदान्तस्य विसर्जनीयस्य सकारः भवति, यह विसर्जनीयान्तस्य पदस्य, विसर्जनीय पदस्य इति तत्र विशेषणं भवति, विसर्जनीय इति तत्र विशेषणं। तो पदान्तस्य विसर्जनस्य एव नहीं अपितु विसर्जनीयान्तस्य पदस्य तत्र सकारः भवति इत्यर्थः स्यात्। पदस्य अधिकारः विसर्जनीयस्य इति तत्र सम्पद्यते। तेन विसर्जनीयान्तं यत् पदं तस्य तत्र सकारः भवति। तेन किं स्यात्? सम्पूर्णस्य वृक्षः इत्यत्र तत्र सकारः स्यात्। तेन वृक्षस्सरत् इत्यस्य उपसिद्धिः न भवति। तेन अत्र अलोन्त्यस्य इति सूत्रस्य प्रवृत्तिर्जायते। तो षष्ठे निर्देष्टुं तस्याल आदेशः स्यात् इति कृत्वा अत्र विसर्जनीयान्तं यत् पदं तस्य अन्त्यः यः अल् तस्य स्थाने सकारः भविष्यति इति तत्र अर्थः स्यात् एतस्य। अत्र चेत् षर् प्रत्याहार विषये योगवाहानां पाठः न स्वीक्रियते तर्हि अल्त्वेन विसर्जनीयस्य ग्रहणं न स्यात्, तस्य स्थाने सकारः न स्यात्, वृक्षस्तरति प्लक्षस्तरति इति रूपसिद्धिः न स्यात्। अतः अत्र षर्षु अपि पाठः स्वीक्रियते अयोगवाहानां, तेन तत्र अल्त्वं गच्छति, अल्त्वेन विसर्जनीयस्य ग्रहणं भवति, फलतः तत्र सकारः सिद्ध्यति। सकारादेशे सति वृक्षस्तरति प्लक्षस्तरति एवं भूतानां प्रयोगाणां सिद्धिर्जायते। इत्थम् अत्र विसर्जनीयस्य अत्र प्रयोजनं वर्तते, तत्र अयोगवाहानां प्रयोजनं वर्तते अलोन्त्य विधि सिद्ध्यर्थम्। भाष्यकारः कथयति एतदपि प्रयोजनं नास्ति। कथं प्रयोजनं नास्ति? तत्र एका परिभाषा स्वीक्रियते, निर्देश्यमानस्य आदेशा भवन्ति। ये आदेशाः ते निर्देश्यमानस्य भवन्ति। अतः निर्देशनं कस्य वर्तते? सूत्र विसर्जनीयस्य इति वर्तते। तेन अत्र भवतु नाम पदस्य इत्यस्य अत्र अधिकारः, विसर्जनीयान्तं यत् पदं तस्य सः भवति इत्यर्थः स्वीक्रियते। तत्रापि निर्दिश्यमानम् अत्र निदृश्यमानः विसर्जनीयः वर्तते, तस्यैव स्थाने स्यात् स्वतः एव, अर्थात् अलोन्त्यस्य इति परिभाषाश्रयणं विनापि विसर्जनीयस्य स्थाने सकारः स्यात्। तदर्थम् एतत् प्रयोजनं नास्ति इति उच्यते। अतः अलोन्त्य विधि इत्यप्रयोजनं तदा उच्यते भवतु नाम एतत् प्रयोजनं न भवतु, किन्तु अपरमपि एकं प्रयोजनं, द्विर्वचनं प्रयोजनं, द्वित्वविधानमपि प्रयोजनं वर्तते। कथं? यदा षर् विषये एतस्य पाठः भवति तत्र यर् प्रत्याहारेपि अयोगवाहानां ग्रहणं स्यात्। तेन अनचिच इति सूत्रेण जिह्वामूलीयस्य उपधमानीयस्य अत्र द्वित्वं स्यात् यर्त्वमादाय। यथा उरः कः उरः पः, उरः कः इत्यत्र जिह्वामूलीयः, उरः पः इत्यत्र उपधमानीयः। अत्र अनचिच इति सूत्रेण अचः परः यः विसर्जनीय रूपः यर्, उरः पः इत्यत्र उपधमानीय रूपः नारायण, तत्र उरः कः इत्यत्र जिह्वामूलीय रूपः यः यर्, उरः पः इत्यत्र यः उपधमानीय रूपः यर्, तस्य स्थाने द्वित्वं भविष्यति। अत्र द्वित्वानां तिरुच्चारणं द्वित्वम्। अत्र जिह्वामूलीयस्य विसर्जनीय तत्र उपधमानीयस्य च वारद्वयम् उच्चारणं स्यात्। अतः तदर्थम् अत्र द्विवचनं करणीयम्। तो एतत् प्रयोजनं भगवता भाष्यकारेण स्वीकृतम्। अतः अत्र किमपि नोक्तम्। कश्चन विचारः तो अनेन आयातं यत्र षर्षु अयोगवाहानां पाठात्
तत्र संयोग संज्ञा विधानाय द्वित्व विधानाय एतेषां प्रयोजनं सिद्ध्यति। अपरं च एकं प्रयोजनं भाष्यकारः प्रदर्शयति। स्थानिवद् भाव प्रतिषेधश्च प्रयोजनम्। स्थानित भाव तत्र निषेधस्य प्रयोजनं भवति। स्थानित भावः केन सूत्रेण भवति? यद्यपि तत्र सूत्रद्वयं वर्तते, स्थानिवदादेशो नल्विधौ अचः परस्मिन् पूर्वविधौ इति सूत्रद्वयं स्थानिभाव विधायकं वर्तते। अत्र सूत्रस्य ग्रहणं वर्तते स्थानिवदादेशो नल्विधौ इति सूत्रस्य ग्रहणं। तस्मिन् विषये एव एतत् प्रयोजनम् उच्यते। यथेह भवति उरः केण उरः पेण अड्व्यवायवितीर्णत्वम् एवं इहापि स्थानिद्भावात् प्राप्नोति व्यूढो रस्केन महोरस्केन। तो उरः काययति इतः उरस्कः। अत्र कई धातोः अत्र क प्रत्यय कृते सति आतुनुपसर्गे का इति सूत्रेण उरस्कः इति उरःकः इति रूपं भवति। तेन उरः केन एवं उरः पाति इति उरःपा उरःपः अत्रापि आतुनुपसर्गः का इति सूत्रेण क प्रत्ययः। तेन अत्र सकारस्य विसर्गे विसर्गस्य च यतोहि अट् सर्षु च पाठः इति अडागम तत्र अट् प्रत्याहारितस्य ग्रहणात् विसर्गस्य उरः केण उरः पेण इत्यत्र णत्वं सिद्ध्यति अड्व्यवायि मत्वा अट्कुपाङ्गवायि इति सूत्रेण। तत्र व्यूढम् उरः यस्य इति व्यूढो रस्कः, महत् उरः यस्य इति महोरस्कः। अत्र बहुव्रीहि समासः शेषात् विभाषे इत्यनेन कप् प्रत्ययः। तेन अत्र यः सकारः तस्य सकारस्य स्थाने अतः किर्कम् इत्यादि सूत्रेण अत्र विसर्गस्थाने सकारः भवति। तेन उरस्क इति भवति। व्यूढोरस्क इति महोरस्क इति। अत्र विसर्गस्य स्थाने ककारः वर्तते सकारः वर्तते। अत्र अस्थानिदादेशो नल्विधौ सूत्रेण अस्थानित भावत्वेन अत्र विसर्जनीयत्वमादाय अत्र णत्वं विधेयम् अट्कुपाङ्गनुवायिसे। तेन महोरस्केण व्यूढोरस्केण इति प्रयोगः स्वीकरणीयः, न तु व्यूढोरस्केन महोरस्केन। तत्रोच्यते यदा एतस्य विसर्गस्य पाठः अट् प्रत्याहारे क्रियते अर्थात् अयुण् इत्यत्र आकारस्य अनन्तरं क्रियते तदा अयम् अल् अपि भवति। तो अत्र अलाश्रयः विधि जायते। सकारादेशः अलाश्रयः विधि भवति। तस्मात् हेतोः अत्र अनल् विधौ इति निषेधः प्रवर्तेत। अनल् विधौ इति निषेधस्य प्रवृत्तत्वात् अत्र स्थानित भावः न भविष्यति। स्थानित भावस्य अभावात् अत्र णत्वं न जायते इति स्वीक्रियते। चेत् उच्यते अत्र पूर्वत्रा सिद्धिये न स्थानिवत् नहीं तत्र चेदुच्यते अत्र यतोहि अलाश्रयः विधिः तो अल विद्यार्थमिदं सूत्रमिति कृत्वा अचः परस्मिन् पूर्वविधौ इति सूत्रस्य अत्र प्रवृत्तिः स्यात्। तदपि न पूर्वत्रा सिद्धिये न स्थानिवत् इति सूत्रेण अत्र अचः परस्मिन् पूर्वविधौ इत्यस्यापि निषेधः स्यात्। फलतः अत्र स्थानित भावस्य प्राप्ते स्थानिदादेशो नल्विधौ सूत्रेण भवति। तस्सः अलाश्रयः विधिः अतः अनल् विधौ इति निषेधः प्रवर्तते। तेन व्यूढोरस्केन महोरस्केन इत्यत्र दोषः न भवति। तो अयमपि कश्चन विचारः भगवता भाष्यकारेण कृतः। अनेन प्रतिपादनेन इत्थं ज्ञायते यत् षर्षु अयोगवाहानां पाठस्य प्रयोजनं यद् वर्तते तत् मुख्यं प्रयोजनं
संयोग संज्ञा रूपम प्रयोजनम। द्वितीयं प्रयोजनम उराहकः उराहपैत्र द्विवचन रूपम प्रयोजनम। तृतीयं प्रयोजनम उराहकेण उराहपेणेत्र उरश्केन महोरश्केन व्यूढोरश्केन इत्यत्र अणत्वबाधनार्थम स्थानिभाव प्रतिषेधस्य प्रयोजनम। एतानि प्रयोजनानि अत्र दर्शितानि। अथ च सर्पिषु धनुषु इत्यत्रापि प्रयोजनं तत्र दत्तं वर्तते। षत्वं प्रयोजनं वर्तते, किन्तु जशभाव षत्व इत्यत्र जशभावस्य यत् प्रयोजनं कथितं वर्तते तत् प्रयोजनं तु भगवता भाष्यकारेण वारितम्। अतः अतएव सामान्येन प्रयोजनं भवतु यत्र यत्र एतस्य अत्र उपदेशे प्रयोजनं वर्तते तत् तत् लक्ष्य सिद्धे तत् प्रयोजनं स्वीकरणीयम् इति कृत्वा अविशेषेण उपदेशः कर्तव्यः इति भाष्यकृता विहितं, तो तत्समीचीनं वर्तते। तो एवं रूपेण अयं विचारः अत्र सम्पन्नः भवति। अग्रे विचारः भवति यत् इमे वर्णाः अर्थवन्तः सन्ति, आयुष्यित अनर्थकाः सन्ति। एतस्मिन् विषये भूयान् विचारः वर्तते, यतोहि अल्पीयसा समयेन एतस्य विचारस्य तत्र विधानं न भवितुमर्हति इति कृत्वा अत्रैव विरम्यते। श्वः एतस्मिन् विषये विचारं तत्र कर्ता स्मः। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।